शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। तर्हि शरीरं नाम किम् इति जातं, तदुत्तरम् इन्द्रियमस्ति। अतः इन्द्रियस्य लक्षणं किम् इति चेत् उच्यते शब्देतरोद्भूतविशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इति। इदानीं विशेषगुणाः के भवन्ति? रूपं गन्धो रसस्पर्शः स्नेहः सांसिद्धिकोद्रवः बुद्ध्यादि भावनान्ताश्च शब्दो वैशेषिका गुणाः। तर्हि एकेते रूप रस गन्ध स्पर्श स्नेह सांसिद्धिकद्रवत्वं बुद्धि सांसिद्धिकोद्रव बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्म संस्कारः। अनन्तरं शब्दः। तर्हि एते भवन्ति विशेषगुणाः। पुनः तत्र एतेषु गुणेषु पुनः विभागः अवान्तरः अनेन ज्ञायते यत् उद्भूतगुणाः अनुद्भूतगुणाः। किम् उद्भूतगुणाः अनुद्भूत विशेषगुणाः एव परम् उद्भूताः अनुद्भूताः इति द्वेधा भवन्ति। किं नाम उद्भूतत्वं किं नाम अनुद्भूतत्वम् इति चेत् उद्भूतत्वं नाम इन्द्रियवेद्यत्वम्। ये गुणाः इन्द्रियवेद्याः भवन्ति ते विशेषगुणाः उद्भूतविशेषगुणाः भवन्ति। ये गुणाः अनुद्भूतगुणाः तेषाम् इन्द्रियवेद्यत्वं न भवति। इदानीं पूर्वम् अपि न्यायबोधन्यवसरे पाठनावसरे किञ्चिदिव चिन्तितं यत् किम् इन्द्रियाः अतीन्द्रियाः वा न वा? इन्द्रियाः ऐन्द्रियाः वा अतीन्द्रियाः वा? इन्द्रियाणि, क्षम्यताम्। इन्द्रियाणि अतीन्द्रियाणि वा ऐन्द्रियाणि वा? इन्द्रियं किम् इन्द्रियेण ज्ञायते न वा? चक्षुरिन्द्रियं नाम किम्? प्राग् आगतम्। चक्षुरिन्द्रियं किं चक्षुरिन्द्रियेण ज्ञायते वा अस्ति इति? तर्हि अस्ति इति कथं ज्ञायते? नासिका घ्राणेन्द्रियं वा? न। किमुच्यते अत्र? इन्द्रियं गन्धग्राहकं घ्राणं किमुच्यते? इन्द्रियं गन्धग्राहकं घ्राणं नासाग्रवर्ती। किमस्ति? नासाग्रवर्ती। नासिका इति नोक्तं, नासाग्रवर्ती इति उक्तम्। तर्हि इन्द्रियम् अतीन्द्रियम् इति उच्यते। अतीन्द्रियत्वं नाम किम्? इन्द्रियजन्यप्रत्यक्षविषयत्वाभावः। तर्हि घ्राणेन्द्रियम् अतीन्द्रियं भवति, किन्तु घ्राणेन्द्रियं पार्थिवं खलु, पार्थिवम् इन्द्रियं। तर्हि पृथिव्यां सर्वत्र गन्धवत्वम् अस्ति वा न वा? अस्ति। अस्ति महोदय। तर्हि पृथिव्यां सर्वत्र गन्धवत्वम् अस्ति चेत् घ्राणेन्द्रियेपि गन्धवत्वम् अस्ति। तर्हि किं घ्राणेन्द्रियं घ्राणेन्द्रियेण गृह्यते वा? यथा गन्धः घ्राणेन्द्रियेण गृह्यते तद्वत् घ्राणेन्द्रियं घ्राणेन्द्रियेण गृह्यते वा? न गृह्यते।
अतः तत्र विशेषगुणः कः अस्ति? यद्यपि गन्धरूपविशेषगुणः अस्ति तथापि सः अनुद्भूतः। अतः तत्र उद्भूतविशेषगुणः नास्ति। तर्हि तत्र उद्भूतविशेषगुण अनाश्रयत्वम् अस्ति। शब्देतरोद्भूतविशेष स च उद्भूतविशेषगुणः शब्देतरः भवेत्। तर्हि शब्देतरोद्भूतविशेषगुण अनाश्रयत्वं घ्राणेन्द्रिये अस्ति। एवमेव ज्ञानकारणमनस्संयोगाश्रयत्वम् अपि अस्ति। इन्द्रिये अस्ति वा ज्ञानकारणमनस्संयोगाश्रयत्वम्? इन्द्रियेण यदा प्रत्यक्षं जायते तदा कथं जायते? तत्र किमपि प्राक् स्मर्यते वा? आत्मा मनसा संयुज्यते इति किमपि उक्तं वा पूर्वम्? किमस्ति? आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन ततः प्रत्यक्षम्। इदं सन्निकर्षनिरूपणावसरे मया उक्तम्। तर्हि तदेव खलु तदा बहुधा उच्यते इदं किं बॉडी प्रेजेंट माइंड एब्सेंट। तर्हि इंद्रिय मनस्संयोगः आदौ आत्ममनस्संयोगः, तदुत्तरम् इंद्रिय मनस्संयोगः, तदुत्तरं विषय इंद्रिय संयोगः, तदुत्तरमेव प्रत्यक्षं भवति। तर्हि ज्ञान कारण मनस्संयोगः नाम कः संयोगः? इंद्रिय मनस्संयोगः। तादृश इंद्रिय मनस्संयोगः इंद्रिये भवति वा न वा? भवति। इंद्रिये भवति। अतः तत्र किं तर्हि सर्वत्र इंद्रिय मनस्संयोगः भवेत्। ज्ञानकारणीभूतः इंद्रिय मनस्संयोगः भवेत्, तदानीमेव प्रत्यक्षं भवति। तर्हि किं जातम् इदानीं? शब्देतर उद्भूत विशेषगुण अनाश्रयत्वम् नाम इदानीं रूपं चक्षुरिन्द्रिये अस्ति, अनुद्भूतं रूपम्, उद्भूतं रूपं नास्ति। एवं रसनेन्द्रिये उद्भूत रसः नास्ति, घ्राणेन्द्रिये उद्भूत गन्धः नास्ति। एवमेव इति एतेषाम्। अनन्तरं मनसि विशेषगुणः अस्ति वा? न किञ्चित् विशेषगुणः अस्ति। मनः खलु अन्यदिन्द्रियं। मनसि विशेषगुणाः सन्ति वा? रूप रस गंध स्पर्श सांसिद्धिक द्रवत्व स्नेह बुद्ध्यादि भावनांत शब्दाः एतेषु गुणेषु मनसि किंचित् कश्चित् गुणः अस्ति वा? अस्ति वा? नास्ति। अत एव तर्कसंग्रहं मूलम् अपेक्षते कंठस्थम् इति उच्यते। तर्हि तत्र विशेषगुणः एव नास्ति। अतः तत्र विशेषगुणानाश्रयत्वं तु अस्ति एव। अनन्तरम् आत्मनि आकाशः भवति श्रवणेन्द्रियं, कर्णशुष्कुल्यवच्छिन्नं नभः। तत्र तु शब्दः उद्भूतः एव भवति इत्यतः शब्द इतरत्वम् इति विशेषणं दत्तं। तत्र शब्देतरोद्भूत विशेषगुणः नास्ति। शब्देतराः कश्चित् यः विशेषगुणः उद्भूतः सः तत्र नास्ति इत्यतः सर्वत्र इन्द्रियेषु समन्वयः भवति। अस्य दलसार्थक्यादिकं व्याख्याने आगच्छति इति कृत्वा अत्र अधिकं नोच्यते। किन्तु अन्ततो गत्वा किमागतं? शब्देतर उद्भूत विशेषगुण अनाश्रयत्वं कुत्र कुत्र अपेक्षते? इंद्रियेषु सर्वत्र। षडिन्द्रियेषु ज्ञानकारण मनस्संयोगाश्रयत्वं सर्वत्र इंद्रिय मनस्संयोगस्तु अपेक्षते एव। किन्तु मानस प्रत्यक्षे आत्ममनस्संयोगः एव। अन्यथा अतिरिक्ततया इंद्रिय मनस्संयोगः नापेक्षते, यतः तत्र मनः एव इन्द्रियं। मनस्संयोगाश्रयत्वं मनसि भवत्येव, अतः तत्र क्लेशः नास्ति इति कृत्वा समन्वयः। एवम् इदानीम् इन्द्रियस्य निरूपणम् अभवत्। तदुत्तरं
शरीरम इंद्रिय विषय भेदात् विषयत्वं नाम किं विषयः नाम कः शरीरेन्द्रिय भिन्नः विषयः शरीर इंद्रिय भिन्नः विषयः एवञ्च गन्धवत् शरीरं पार्थिव शरीरं गन्धवदिन्द्रियं पार्थिवेन्द्रियम् इदानीं गन्धवदिन्द्रियं नाम कीदृशगन्धः अस्ति इन्द्रिये इत्युक्तौ अनुद्भूतगन्धः अस्ति उद्भूतगन्धः तत्र नास्ति अनुद्भूतगन्धवदिन्द्रियं किं पार्थिवेन्द्रियं तदुत्तरं गन्धवान् विषयः पार्थिवविषयः इति तत्तल्लक्षणं बोध्यम् पार्थिवं शरीरं दर्शयति शरीरमिति इन्द्रियं दर्शयति इन्द्रियमिति गन्धग्राहकमिति प्रयोजनकथनम् किमर्थं गन्धग्राहकं घ्राणमित्युच्यते गन्धग्राहकत्वं किं घ्राणस्य लक्षणं वा इत्युक्तौ गन्धग्राहकत्वमिति घ्राणस्य प्रयोजनम् इति उच्यते घ्राणेन्द्रियेण किं क्रियते गन्धः गृह्यते गन्धग्राहकत्वं नाम किं गन्धग्राहकत्वं नाम किं गन्धविषयक प्रत्यक्षजनकत्वं गन्धविषयक प्रत्यक्षजनकत्वं किमर्थम् इदं लक्षणं न भवति यतः लक्षणं पूर्वमुक्तं गन्धवदिन्द्रियं पार्थिवेन्द्रियम् इति पार्थिवेन्द्रियं नाम किं घ्राणेन्द्रियं भवति अतः पुनः गन्धवदिन्द्रियत्वं गन्धवत्वे सति इन्द्रियत्वं यदि घ्राणेन्द्रियस्य लक्षणं तर्हि पुनः गन्धग्राहकं घ्राणमिति किमर्थम् उच्यते इति चेत् तत्र प्रयोजनकथनार्थं मूले गन्धग्राहकम् इत्युक्तं न तु लक्षणकथनार्थम् इति अभिप्रायः तर्हि घ्राणेन्द्रियस्य लक्षणं किं गन्धवत्वे सति इन्द्रियत्वं गन्धवत्वे सति इन्द्रियत्वम् इति घ्राणेन्द्रियस्य लक्षणं भवति घ्राणं नाम किं संज्ञा नासाग्रेत्याश्रयोक्तिः नासाग्रं तस्य आश्रयः अत्र पश्यन्तु नासाग्रवर्ती इत्यनेन नासाग्रे विद्यमानं तर्हि तद् सः आश्रयः भवति विषयः मृत्पाषाणादिः जातम् शीतस्पर्शवत्यापः इत्यादिकं तदुत्तरं किमुच्यते अपां लक्षणमाह शीतेति उत्पन्नविनष्टे जले अव्याप्तिवारणाय शीतस्पर्श समानाधिकरणद्रव्यत्वापरजातिमत्वे तात्पर्यम् इदं पुनः मया विवृत्य वक्तव्यं वा विव्रिय वक्तव्यं वा किं शीतस्पर्श सामानाधिकरण्यं नाम किं द्रव्यत्व अपरत्वं नाम किम् अनन्तरम् इदं सामानाधिकरण्यं कुत्र विशेषणं शीतस्पर्श सामानाधिकरण्यं जातौ कीदृश जातौ द्रव्यत्व अपरजातौ अपरत्वं नाम किम् तदधिकरणवृत्ति अत्यन्ताभाव प्रतियोगित्वं न्यूनवृत्तित्वं न्यूनवृत्तित्वं अनन्तरं जले उत्पन्नविनष्टे जलम् उत्पन्नविनष्टं जलं नाम किं तत्र क्षणप्रक्रिया का इति सर्वापि तत्रस्थमेव पूर्वोक्तमेव अत्रापि समन्वयितव्यं चिन्तने इदं सर्वं कर्तव्यं भवति अनन्तरं पुनः अत्र आशङ्का यथा तत्र जले गन्धः अपि ज्ञायते इति शङ्का अत्र तु शीतं शिलातलं नाम किं पाषाणः तर्हि शीतं शिलातलं तर्हि पाषाणे शैत्यम् अनुभूयते रात्रिषु अथवा यदा वृष्टिर्भवति तदा तर्हि पृथिव्यां शीतस्पर्शस्य अनुभवः अस्ति इति कृत्वा पुनः अतिव्याप्तिशङ्का इति चेत् इत्यादौ जलसम्बन्धादेव शीतस्पर्शभानमिति नातिव्याप्तिः अन्यत् सर्वं पूर्वरीत्या व्याख्येयम् इन्द्रियत्वलक्षणमुक्तं गन्धवान् विषयः इत्युक्तं प्रकृते गन्धवत् शरीरम् इत्युक्तं तत्र अत्र तु शीतस्पर्शवत् शरीरं केवलम् अत्र किमस्ति शरीरं वरुणलोके इदं शरीरं प्रसिद्धं न तु अस्माकं तत्र मनुष्यलोके इति अभिप्रायः किमर्थं शरीरम् अपेक्षते शरीरं भोगायतनम् इति तत्र उक्तम् उपभोगार्थमेव सुखदुःखोपभोगार्थं शरीरं साधनम् अपेक्षते इति कृत्वा वरुणलोके सुखदुःखोपभोगः केन भवति इत्युक्तौ कथं भवति इत्युक्तौ तत्र तत्रस्थ जलीय शरीरेण भवति इत्यभिप्रायः अन्यत् सर्वं पूर्वरीत्या व्याख्येयम् उष्णस्पर्शवत् तेजः अत्रापि तेजसः लक्षणमाह उष्णस्पर्शवती उष्णं जलम् इति प्रतीतेः तेजस्सम्बन्धानुविधायित्वात् नातिव्याप्तिः अत्रापि पुनः जले उष्णं जलं सर्वदा स्नानं तु उष्णजलेन क्रियते तर्हि तत्र जलं खलु उष्णमस्ति कथं तेजसि उष्णम् किम् उष्णस्पर्शवत्वं तेजसः एव लक्षणं कथं जले अतिव्याप्तिरिति चेत् तत्रापि उष्णसम्बन्धवशादेव तत्र भवति यदा तु तेजस्सम्बन्धः तत्र न भवति तदा तु पुनः
तत्र औष्ण्यं न्यानुभूयते विषयं विभजते विषयं च विषविषयश्चतुर्विधः भौमदिव्यौदर्याकरजभेदात् तत्र भौमं मन्यादी ननु अत्र इदानीं दिव्यमबिन्दनं विद्युदादि भुक्तस्य परिणामहेतुरुदर्यम् आकरजं सुवर्णादि अत्र आकरजं सुवर्णादि इत्यत्र आशङ्का इदम् अनन्तरं भवतु इदानीं मास्तु तर्हि एतावत्पर्यन्तमेव अत्र भवतु इदं यत् तैजसः इदं सुवर्णस्य तैजसत्वम् यदस्ति तदनन्तरं भवतु